अथ 93तमः सर्गः। तया महत्या यायिन्या ध्वजिन्या वनवासिनः अर्दितायूथपामत्ताः सयूथाः सम्प्रदुद्रुवुः। ऋक्षाः पृषतमुख्याश्च रुरवश्च समन्ततः दृश्यन्ते वनवाटेषु गिरिष्वपि नदीषु च। ससम्प्रतस्थे धर्मात्मा प्रीतो दशरथात्मजः वृतो महत्या नादिन्या सेनया चतुरङ्गया। सागरौघनिभासेन भरतस्य महात्मनः महीम् सञ्छादयामास प्रावृषिद्यामिवाम्बुदः। तुरङ्गौघैरवतता वारणैश्च महाबलैः अनालक्ष्याचिरम् कालम् तस्मिन् काले बभूवसा। स गत्वा दूरमध्वानम् सम्परिश्रान्तवाहनः उवाच वचनम् श्रीमान् वसिष्ठम् मन्त्रिणाम् वरम्। यादृशम् लक्ष्यते रूपम् यथा चैव मया श्रुतम् व्यक्तम् प्राप्ता स्म तम् देशम् भरद्वाजोऽयमब्रवीत्। अयम् गिरिश्चित्रकूटस्तथा मन्दाकिनी नदी एतत् प्रकाशते दूरात् नीलमेघनिभम् वनम्। गिरेः सानूनि रम्याणि चित्रकूटस्य सम्प्रति वारणैरवमृद्यन्ते मामकैः पर्वतोपमैः। मुञ्चन्ति कुसुमान्येते नगाः पर्वतसानुषु नीला इवातपापाये तोयम् तोयधराघनाः। किन्नराचरितम् देशम् पश्य शत्रुघ्नपर्वते हयैः समन्तादाकीर्णम् मकरैरिव सागरम्। एते मृगगणा भान्ति शीघ्रवेगाः प्रचोदिताः वायुप्रविद्धाः शरदि मेघजाला इवाम्बरे। कुर्वन्ति कुसुमापीडान् शिरः सुसुरभीनमी मेघप्रकाशैः फलकैर्दाक्षिणात्यानरा यथा। निष्कूजमिव भूत्वेदम् वनम् घोरप्रदर्शनम् अयोध्येव जनाकीर्णा सम्प्रति प्रतिभाति मे। खुरैरुदीरितो रेणुर्दिवम् प्रच्छाद्य तिष्ठति तम् वहत्यनिलः शीघ्रम् कुर्वन्निव मम प्रियम्। स्यन्दनाम् स्तुरगोपेतान् सूतमुख्यैरधिष्ठितान् एतान् सम्पततः शीघ्रम् पश्य शत्रुघ्नकानने। एतान् वित्रासितान् पश्य बर्हिणः प्रियदर्शनान् एवमापततः शैलमधिवासम् पतत्रिणः। अतिमात्रमयम् देशो मनोज्ञः प्रतिभाति मे। तापसानाम् निवासोऽयम् जक्तम् स्वर्गपथो नघा। मृगामृगीभिः सहिता बहवः पृषता वने मनोज्ञरूपा लक्ष्यन्ते कुसुमैरिव चित्रिताः। साधुसैन्याः प्रतिष्ठन्ताम् विचिन्वन्तु च काननम् यथा तौ पुरुषव्याघ्रौ दृश्येते रामलक्ष्मणौ। भरतस्य वचः श्रुत्वा पुरुषाः शस्त्रपाणयः विविशुस्तद्वनम् शूरा धूमाग्रम् ददृशुस्ततः। ते समालोक्य धूमाग्रमूचुर्भरतमागताः नामनुष्ये भवत्यग्निर्व्यक्तमत्रैव राघवौ। अथ नात्र नरव्याघ्रौ राजपुत्रौ परन्तपौ अन्ये रामोपमाः सन्ति व्यक्तमत्र तपस्विनः। तच्छ्रुत्वा भरतस्तेषाम् वचनम् साधु सम्मतम् सैन्यानुवाच सर्वांस्तानमित्रबलमर्दनः। यत्ता भवन्तस्तिष्ठन्तु नेतो गन्तव्यमग्रतः। अहमेव गमिष्यामि सुमन्त्रो धृतिरेव च। एवमुक्तास्ततः सैन्यास्तत्र तस्थुः समन्ततः। भरतो यत्र धूमाग्रम् तत्र दृष्टिम् समादधत्। व्यवस्थिता या भरतेन सा च मूर्निरीक्षमाणापि च भूमिमग्रतः। बभूव हृष्टा न चिरेण जानति प्रियस्य रामस्य समागमम् तदा। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अयोध्याकाण्डे 93तमः सर्गः।